ॐ हषकालह्रीं जूं हसकालह्रीं साहसकालह्रीं ॐ त्र्यम्बकं यजामहे हसकालह्रीं सुगन्धिं पुष्टिवर्धनम् हसकालह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृता ॐ त्र्यम्बकं यजामहे कैलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकालह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृता ॐ हसकालह्रीं जूं हसकालह्रीं साहसकालह्रीं ॐ त्र्यम्बकं यजामहे हसकालह्रीं सुगन्धिं पुष्टिवर्धनम् हसकालह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृता ॐ त्र्यम्बकं यजामहे कैलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकालह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृता ॐ हसकालह्रीं जूं हसकालह्रीं साहसकालह्रीं ॐ त्र्यम्बकं यजामहे हसकालह्रीं सुगन्धिं पुष्टिवर्धनम् हसकालह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृता ॐ त्र्यम्बकं यजामहे कैलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकालह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृता ॐ हसकालह्रीं जूं हसकालह्रीं साहसकालह्रीं ॐ त्र्यम्बकं यजामहे हसकालह्रीं सुगन्धिं पुष्टिवर्धनम् हसकालह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृता ॐ त्र्यम्बकं यजामहे कैलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकालह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृता ॐ हसकालह्रीं जूं हसकालह्रीं साहसकालह्रीं ॐ त्र्यम्बकं यजामहे हसकालह्रीं सुगन्धिं पुष्टिवर्धनम् हसकालह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृता
ॐ त्र्यम्बकं यजामहे कायेलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् शकलह्रीं मृत्योर्मुच्यमामृतात् ॐ हसकलह्रीं जूं हसकलह्रीं सहसकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृतात् ॐ त्र्यम्बकं यजामहे कायेलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृतात् ॐ हसकलह्रीं जूं हसकलह्रीं सहसकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृतात् ॐ त्र्यम्बकं यजामहे कायेलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृतात् ॐ हसकलह्रीं जूं हसकलह्रीं सहसकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृतात् ॐ त्र्यम्बकं यजामहे कायेलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृतात् ॐ हसकलह्रीं जूं हसकलह्रीं सहसकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृतात् ॐ त्र्यम्बकं यजामहे कायेलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृतात्
मृत्योर्मुच्यमामृतात्। ॐ हषकलह्रीं जूं हसकलह्रीं साहसकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृतात्। ॐ त्र्यम्बकं यजामहे कैलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृतात्। ॐ हसकलह्रीं जूं हसकलह्रीं साहसकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृतात्। ॐ त्र्यम्बकं यजामहे कैलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृतात्। ॐ हसकलह्रीं जूं हसकलह्रीं साहसकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृतात्। ॐ त्र्यम्बकं यजामहे कैलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृतात्। ॐ हसकलह्रीं जूं हसकलह्रीं साहसकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृतात्। ॐ त्र्यम्बकं यजामहे कैलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृतात्। ॐ हसकलह्रीं जूं हसकलह्रीं साहसकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम्
हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्युर्मुच्यमामृतात्। ॐ त्र्यम्बकं यजामहे कायेलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्युर्मुच्यमामृतात्। ॐ हसकलह्रीं जूं हसकलह्रीं सहसकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्युर्मुच्यमामृतात्। ॐ त्र्यम्बकं यजामहे कायेलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्युर्मुच्यमामृतात्। ॐ हसकलह्रीं जूं हसकलह्रीं सहसकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्युर्मुच्यमामृतात्। ॐ त्र्यम्बकं यजामहे कायेलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्युर्मुच्यमामृतात्। ॐ हसकलह्रीं जूं हसकलह्रीं सहसकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्युर्मुच्यमामृतात्। ॐ त्र्यम्बकं यजामहे कायेलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्युर्मुच्यमामृतात्। ॐ हसकलह्रीं जूं हसकलह्रीं सहसकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्युर्मुच्यमामृतात्। ॐ
त्र्यम्बकं यजामहे कायैलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनात् सकलह्रीं मृत्योर्मुच्यमामृतात्। ॐ हसकलह्रीं जूं हसकलह्रीं सकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनात् सकलह्रीं मृत्योर्मुच्यमामृतात्। ॐ त्र्यम्बकं यजामहे कायैलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनात् सकलह्रीं मृत्योर्मुच्यमामृतात्। ॐ हसकलह्रीं जूं हसकलह्रीं सकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनात् सकलह्रीं मृत्योर्मुच्यमामृतात्। ॐ त्र्यम्बकं यजामहे कायैलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनात् सकलह्रीं मृत्योर्मुच्यमामृतात्। ॐ हसकलह्रीं जूं हसकलह्रीं सकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनात् सकलह्रीं मृत्योर्मुच्यमामृतात्। ॐ त्र्यम्बकं यजामहे कायैलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनात् सकलह्रीं मृत्योर्मुच्यमामृतात्। ॐ हसकलह्रीं जूं हसकलह्रीं सकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनात् सकलह्रीं मृत्योर्मुच्यमामृतात्। ॐ त्र्यम्बकं यजामहे कायैलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनात् सकलह्रीं मृत्योर्मुच्यमामृतात्। ॐ हसकलह्रीं जूं हसकलह्रीं सकलह्रीं ॐ
त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्युर्मुच्यमामृतात् ॐ त्र्यम्बकं यजामहे कायैलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृतात् ॐ हसकलह्रीं जूं हसकलह्रीं सहसकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्युर्मुच्यमामृतात् ॐ त्र्यम्बकं यजामहे कायैलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृतात् ॐ हसकलह्रीं जूं हसकलह्रीं सहसकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृतात् ॐ त्र्यम्बकं यजामहे कायैलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृतात् ॐ हसकलह्रीं जूं हसकलह्रीं सहसकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृतात् ॐ त्र्यम्बकं यजामहे कायैलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृतात् ॐ हसकलह्रीं जूं हसकलह्रीं सहसकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम्
हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्युर्मुच्यमामृतात्। ॐ त्र्यम्बकं यजामहे कायेलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्युर्मुच्यमामृतात्। ॐ हसकलह्रीं जूं हसकलह्रीं सकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्युर्मुच्यमामृतात्। ॐ त्र्यम्बकं यजामहे कायेलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्युर्मुच्यमामृतात्। ॐ हसकलह्रीं जूं हसकलह्रीं सकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्युर्मुच्यमामृतात्। ॐ त्र्यम्बकं यजामहे कायेलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्युर्मुच्यमामृतात्। ॐ हसकलह्रीं जूं हसकलह्रीं सकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्युर्मुच्यमामृतात्। ॐ त्र्यम्बकं यजामहे कायेलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्युर्मुच्यमामृतात्। ॐ हसकलह्रीं जूं हसकलह्रीं सकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्युर्मुच्यमामृतात्। ॐ त्र्यम्बकं यजामहे कायेलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्युर्मुच्यमामृतात्।
हसकलरीमुच्चीयमामृता ॐ हसकलरीं जूं हसकलरीं शाहसकलरीं ॐ त्र्यम्बकं यजामहे हसकलरीं सुगन्धिं पुष्टिवर्धनम् हसकलरीं उर्वारुकमिव बन्धनान् सकलरीं मृत्युर्मुच्चीयमामृता ॐ त्र्यम्बकं यजामहे कायैलरीं सुगन्धिं पुष्टिवर्धनम् हसकलरीं उर्वारुकमिव बन्धनान् सकलरीं मृत्योर्मुच्चीयमामृतात् ॐ हसकलरीं जूं हसकलरीं साहसकलरीं ॐ त्र्यम्बकं यजामहे हसकलरीं सुगन्धिं पुष्टिवर्धनम् हसकलरीं उर्वारुकमिव बन्धनान् सकलरीं मृत्युर्मुच्चीयमामृता ॐ त्र्यम्बकं यजामहे कायैलरीं सुगन्धिं पुष्टिवर्धनम् हसकलरीं उर्वारुकमिव बन्धनान् सकलरीं मृत्योर्मुच्चीयमामृता ॐ हसकलरीं जूं हसकलरीं साहसकलरीं ॐ त्र्यम्बकं यजामहे हसकलरीं सुगन्धिं पुष्टिवर्धनम् हसकलरीं उर्वारुकमिव बन्धनान् सकलरीं मृत्योर्मुच्चीयमामृता ॐ त्र्यम्बकं यजामहे कायैलरीं सुगन्धिं पुष्टिवर्धनम् हसकलरीं उर्वारुकमिव बन्धनान् सकलरीं मृत्योर्मुच्चीयमामृता ॐ हसकलरीं जूं हसकलरीं शाहसकलरीं ॐ त्र्यम्बकं यजामहे हसकलरीं सुगन्धिं पुष्टिवर्धनम् हसकलरीं उर्वारुकमिव बन्धनान् सकलरीं मृत्योर्मुच्चीयमामृता ॐ त्र्यम्बकं यजामहे कायैलरीं सुगन्धिं पुष्टिवर्धनम् हसकलरीं उर्वारुकमिव बन्धनान् सकलरीं मृत्योर्मुच्चीयमामृतात् ॐ हसकलरीं जूं हसकलरीं साहसकलरीं ॐ त्र्यम्बकं यजामहे हसकलरीं सुगन्धिं पुष्टिवर्धनम् हसकलरीं उर्वारुकमिव बन्धनान्
सकलह्रीं मृत्युर्मुच्येयमामृता ॐ त्र्यम्बकं यजामहे कायेलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनात् सकलह्रीं मृत्युर्मुच्येयमामृतात् ॐ हसकलह्रीं जूं हसकलह्रीं सकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनात् सकलह्रीं मृत्युर्मुच्येयमामृतात् ॐ त्र्यम्बकं यजामहे कायेलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनात् सकलह्रीं मृत्युर्मुच्येयमामृतात् ॐ हसकलह्रीं जूं हसकलह्रीं सकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनात् सकलह्रीं मृत्युर्मुच्येयमामृतात् ॐ त्र्यम्बकं यजामहे कायेलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनात् सकलह्रीं मृत्युर्मुच्येयमामृतात् ॐ हसकलह्रीं जूं हसकलह्रीं सकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनात् सकलह्रीं मृत्युर्मुच्येयमामृतात् ॐ त्र्यम्बकं यजामहे कायेलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनात् सकलह्रीं मृत्युर्मुच्येयमामृतात् ॐ हसकलह्रीं जूं हसकलह्रीं सकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनात् सकलह्रीं मृत्युर्मुच्येयमामृतात् ॐ त्र्यम्बकं यजामहे कायेलह्रीं सुगन्धिं पुष्टिवर्धनम्
हसकलह्रीं उर्वारुकमिव बन्धना सकलह्रीं मृत्योर्मुच्यमामृता ॐ हसकलह्रीं जूं हसकलह्रीं शाः सकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धना सकलह्रीं मृत्योर्मुच्यमामृता ॐ त्र्यम्बकं यजामहे कायैलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धना सकलह्रीं मृत्योर्मुच्यमामृता ॐ हसकलह्रीं जूं हसकलह्रीं शाः सकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धना सकलह्रीं मृत्योर्मुच्यमामृता ॐ त्र्यम्बकं यजामहे कायैलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धना सकलह्रीं मृत्योर्मुच्यमामृता ॐ हसकलह्रीं जूं हसकलह्रीं शाः सकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धना सकलह्रीं मृत्योर्मुच्यमामृता ॐ त्र्यम्बकं यजामहे कायैलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धना सकलह्रीं मृत्योर्मुच्यमामृता ॐ हसकलह्रीं जूं हसकलह्रीं शाः सकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धना सकलह्रीं मृत्योर्मुच्यमामृता ॐ त्र्यम्बकं यजामहे कायैलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धना सकलह्रीं मृत्योर्मुच्यमामृता ॐ हसकलह्रीं जूं हसकलह्रीं शाः सकलह्रीं ॐ त्र्यम्बकं यजामहे
यजामहे सकलर्हीं सुगन्धिं पुष्टिवर्धनम् सकलर्हीं उर्वारुकमिव बन्धनान् सकलर्हीं मृत्युर्मुच्यमामृता ॐ त्र्यम्बकं यजामहे कायैलह्रीं सुगन्धिं पुष्टिवर्धनम् सकलर्हीं उर्वारुकमिव बन्धनान् सकलर्हीं मृत्युर्मुच्यमामृता ॐ हसकलर्हीं जूं हसकलर्हीं साः सकलर्हीं ॐ त्र्यम्बकं यजामहे हसकलर्हीं सुगन्धिं पुष्टिवर्धनम् सकलर्हीं उर्वारुकमिव बन्धनान् सकलर्हीं मृत्युर्मुच्यमामृता ॐ त्र्यम्बकं यजामहे कायैलह्रीं सुगन्धिं पुष्टिवर्धनम् सकलर्हीं उर्वारुकमिव बन्धनान् सकलर्हीं मृत्युर्मुच्यमामृता ॐ हसकलर्हीं जूं हसकलर्हीं शाः सकलर्हीं ॐ त्र्यम्बकं यजामहे सकलर्हीं सुगन्धिं पुष्टिवर्धनम् सकलर्हीं उर्वारुकमिव बन्धनान् सकलर्हीं मृत्युर्मुच्यमामृता ॐ त्र्यम्बकं यजामहे कायैलह्रीं सुगन्धिं पुष्टिवर्धनम् सकलर्हीं उर्वारुकमिव बन्धनान् सकलर्हीं मृत्युर्मुच्यमामृता ॐ हसकलर्हीं जूं हसकलर्हीं साः सकलर्हीं ॐ त्र्यम्बकं यजामहे सकलर्हीं सुगन्धिं पुष्टिवर्धनम् सकलर्हीं उर्वारुकमिव बन्धनान् सकलर्हीं मृत्युर्मुच्यमामृता ॐ त्र्यम्बकं यजामहे कायैलह्रीं सुगन्धिं पुष्टिवर्धनम् सकलर्हीं उर्वारुकमिव बन्धनान् सकलर्हीं मृत्युर्मुच्यमामृता ॐ हसकलर्हीं जूं हसकलर्हीं साः सकलर्हीं ॐ त्र्यम्बकं यजामहे सकलर्हीं सुगन्धिं पुष्टिवर्धनम् सकलर्हीं उर्वारुकमिव बन्धनान् सकलर्हीं मृत्युर्मुच्यमामृता ॐ त्र्यम्बकं यजामहे कायैलह्रीं सुगन्धिं पुष्टिवर्धनम् सकलर्हीं उर्वारुकमिव बन्धनान्
शकलह्रीं मृत्योर्मुच्यमामृता ॐ हसकलह्रीं जूं हसकलह्रीं सकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृता ॐ त्र्यम्बकं यजामहे कायैलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृतात् ॐ हसकलह्रीं जूं हसकलह्रीं सहसकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृता ॐ त्र्यम्बकं यजामहे कायैलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृतात् ॐ हसकलह्रीं जूं हसकलह्रीं सहसकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृता ॐ त्र्यम्बकं यजामहे कायैलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृता ॐ हसकलह्रीं जूं हसकलह्रीं सहसकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृता ॐ त्र्यम्बकं यजामहे कायैलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्योर्मुच्यमामृतात् ॐ हसकलह्रीं जूं हसकलह्रीं सहसकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम्
हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्युर्मुच्यमामृता ॐ त्र्यम्बकं यजामहे कायेलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्युर्मुच्यमामृता ॐ हसकलह्रीं जूं हसकलह्रीं सकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्युर्मुच्यमामृता ॐ त्र्यम्बकं यजामहे कायेलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्युर्मुच्यमामृता ॐ हसकलह्रीं जूं हसकलह्रीं सकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्युर्मुच्यमामृता ॐ त्र्यम्बकं यजामहे कायेलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्युर्मुच्यमामृता ॐ हसकलह्रीं जूं हसकलह्रीं सकलह्रीं ॐ त्र्यम्बकं यजामहे हसकलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्युर्मुच्यमामृता ॐ त्र्यम्बकं यजामहे कायेलह्रीं सुगन्धिं पुष्टिवर्धनम् हसकलह्रीं उर्वारुकमिव बन्धनान् सकलह्रीं मृत्युर्मुच्यमामृता